श्री सिद्धिदात्री दुर्गा अष्टोत्तरशतनामावली। ॐ वागीश्वर्यै नमः। ॐ सर्वमन्त्रमयायै नमः। ॐ विद्यायै नमः। ॐ सर्वमन्त्राक्षरमयायै नमः। ॐ वरायै नमः। ॐ मधुस्रवायै नमः। ॐ श्रवणायै नमः। ॐ भ्रामर्यै नमः। ॐ भ्रमरालयायै नमः। ॐ मातृमण्डलमध्यस्थायै नमः। ॐ मातृमण्डलवासिन्यै नमः। ॐ कुमारजनन्यै नमः। ॐ क्रूरायै नमः। ॐ सुमुख्यै नमः। ॐ ज्वरनाशिन्यै नमः। ॐ अतीतायै नमः। ॐ विद्यमानायै नमः। ॐ भाविन्यै नमः। ॐ प्रीतिमन्दिरायै नमः। ॐ सर्वसौख्यदात्रै नमः। ॐ अतिशक्तायै नमः। ॐ आहारपरिणामिन्यै नमः। ॐ निदानायै नमः। ॐ पञ्चभूतस्वरूपायै नमः। ॐ भवसागरतारिण्यै नमः। ॐ अर्भकायै नमः। ॐ कालभवायै नमः। ॐ कालवर्तिन्यै नमः। ॐ कळङ्करहितायै नमः। ॐ हरिस्वरूपायै नमः। ॐ चतुष्षष्ट अभ्युदयदायिन्यै नमः। ॐ जीर्णायै नमः। ॐ जीर्णवस्त्रायै नमः। ॐ कृतकेतनायै नमः। ॐ हरिवल्लभायै नमः। ॐ अक्षरस्वरूपायै नमः। ॐ रतिप्रीत्यै नमः। ॐ रतिरागविवर्धिन्यै नमः। ॐ पञ्चपातकहरायै नमः। ॐ पञ्चश्रेष्ठायै नमः। ॐ आशाधारायै नमः। ॐ पञ्चवित्तवातायै नमः। ॐ पङ्क्तिस्वरूपिण्यै नमः। ॐ पञ्चस्थानविभाविन्यै नमः। ॐ उदक्यायै नमः। ॐ वृषभाङ्कायै नमः। ॐ त्रिमूर्त्यै नमः। ॐ धूम्रकृत्यै नमः। ॐ प्रस्रवणायै नमः। ॐ बहिःस्थितायै नमः। ॐ रजसे नमः। ॐ शुक्लायै नमः। ॐ धराशक्त्यै नमः। ॐ जरायुषायै नमः। ॐ गर्भधारिण्यै नमः। ॐ त्रिकालज्ञायै नमः। ॐ त्रिलिङ्गायै नमः। ॐ त्रिमूर्त्यै नमः। ॐ पुरवासिन्यै नमः। ॐ अरागायै नमः। ॐ परकामतत्त्वायै नमः। ॐ रागिण्यै नमः। ॐ प्राच्यावाच्यायै नमः। ॐ प्रतीच्यायै नमः। ॐ उदीच्यायै नमः। ॐ उदग्दिशायै नमः। ॐ अहङ्कारात्मिकायै नमः। ॐ अहङ्कारायै नमः। ॐ बालवामायै नमः। ॐ प्रियायै नमः। ॐ सृक्स्रवायै नमः। ॐ समिध्यै नमः। ॐ सुश्रद्धायै नमः। ॐ श्राद्धदेवतायै नमः। ॐ मात्रे नमः। ॐ मातामह्यै नमः। ॐ तृप्तिरूपायै नमः। ॐ पितृमात्रे नमः। ॐ पितामह्यै नमः। ॐ स्नुषादायै नमः। ॐ दौहित्रदायै नमः। ॐ नादिन्यै नमः। ॐ पुत्रै नमः। ॐ स्तनदायै नमः। ॐ स्तनधरायै नमः। ॐ विश्वयोन्यै नमः। ॐ स्तनप्रदायै नमः। ॐ शिशुरूपायै नमः। ॐ सङ्गरूपायै नमः। ॐ लोकपालिन्यै नमः। ॐ नन्दिन्यै नमः। ॐ खट्वाङ्गधारिण्यै नमः। ॐ सकड्गायै नमः। ॐ सबाणायै नमः। ॐ भानुवर्तिन्यै नमः। ॐ विरुद्धाक्षै नमः। ॐ महिषासृक्प्रियायै नमः। ॐ कौशिक्यै नमः। ॐ उमायै नमः। ॐ शाकाम्बर्यै नमः। ॐ श्वेतायै नमः। ॐ कृष्णायै नमः। ॐ कैटभनाशिन्यै नमः। ॐ हिरण्याक्षै नमः। ॐ शुभलक्षणायै नमः। इति श्री सिद्धिदात्री दुर्गा अष्टोत्तरशतनामावली सम्पूर्णम्।